श्रीसूर्याष्टकम्। श्रीगणेशाय नमः। प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणम्। गतो मैत्र्यं पृथ्वी सुरकुलपतिर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। मृगाङ्के मूर्तित्वं यमरगणभरताकृत इति नृणां वर्मात्मात्मो क्षीणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम्। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। वृषात्वं च श्वेत्यौ ठयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः। तुले मेषे यातो रचयति समानं दिननिशम्। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। वहन्ति यं यश्वा अरुणविनियुक्तः प्रमुदिसा त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं। न जीवानां यं वै विषयति मनो वागवसरो। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतः चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं। निबध्नन्ति नागा रथमपि च नागा युतबला। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं। सदा तेजोराशिं त्रिविमथ पापौघशमनं। नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं। मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं। त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश्। चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम्। प्रभाते यस्मिन्नभ्युदितसमये
कर्मसु नृणाम् प्रवर्ते द्वये चेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथ्वी सुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं यमरगणभरताकृत इति नृणां वर्मात्मात्मो क्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भू रुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ धयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशां नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिशाः त्रयीरूपं साक्ष्या ददति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविमथ पापघशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वये चेतो गतिरपि च शीतापहरणम्
गतो मैत्र्यं पृथ्वी सुरकुलपतिर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं यमरगणभरताकृत इति नृणां वर्मात्मात्मो क्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ धयति दिनमानन्दगमनस्तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिशाः त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविवमथ पापघशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश्च चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथ्वी सुरकुलपतिर्यश्च तमहं नमामि श्रीसूर्यं
तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं यमरगणभरताकृत इति नृणां वर्मात्मात्मो क्षीणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसादीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ धयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिसा त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविमथ पापघशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वै चेतो गतिरपि च शीतापहरणं गतो मैत्र्यं पृथ्वी सुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे
बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं यमरगणभरताकृत इति नृणां वर्मात्मात्मो क्षीणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भू रुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ धयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशां नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिशाः त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतः चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविमथ पापघशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वै चेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथ्वी सुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं
कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं यमरगणभरताकृत इति नृणां वर्मात्मात्मो क्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ धयति दिनमानन्दगमनस्तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिशाः त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविमथ पापघशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश्च चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वै चेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथ्वी सुरकुलपतिर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं
मृगाङ्के मूर्तित्वं यमर्गणभरताकृत इति नृणां वर्मात्मात्मो क्षीणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ ठयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिसा त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविवमथ पापौघशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वै चेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथ्वी सुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं यमर्गणभरताकृत इति
नृणां वर्मात्मात्मो क्षीणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ धयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिसा त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविमथ पापगशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वै चेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथ्वी सुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं यमरगणभरताकृत इति नृणां वर्मात्मात्मो क्षीणितविदुषां यश्च यजतां
क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो भूरुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ ठयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिसा त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविमथ पापघशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वैचेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथ्वी सुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं यमरगणभरताकृत इति नृणां वर्मात्मात्मो क्षिणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं
तिमिरहरणं शान्तशरणं दिशः खं कालो रुदधिरचलं चाक्षुषमिदं विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ धयति दिनमानन्दगमनस्तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिसा त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविमथ पापौघशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम् प्रभाते यस्मिन्नभ्युदितसमये कर्मसु नृणां प्रवर्ते द्वै चेतो गतिरपि च शीतापहरणम् गतो मैत्र्यं पृथ्वी सुरकुलपतेर्यश्च तमहं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं त्रिनेत्रोऽप्यञ्जल्या सुरमुकुटसंवृष्टचरणे बलिं नीत्वा नित्यं स्तुतिमुदितकालास्तसमये निधानं यस्यायं कुरुत इति धाम्नामधिपति नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मृगाङ्के मूर्तित्वं यमरगणभरताकृत इति नृणां वर्मात्मात्मो क्षीणितविदुषां यश्च यजतां क्रतुर्लोकानां यो लयभरभवेषु प्रभुरयं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं दिशः खं कालो रुदधिरचलं चाक्षुषमिदं
विभागो येनायं निखिलमहसा दीपयति तान् स्वयं शुद्धं संविनिरतिशयमानन्दमजरम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वृषात्वं च श्वेत्यौ धयति दिनमानन्दगमनस् तथा वृद्धिं रात्रेः प्रकटयति कीटाज्जवगतिः तुले मेषे यातो रचयति समानं दिननिशम् नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं वहन्ति यं यश्वा अरुणविनियुक्ताः प्रमुदिसा त्रयीरूपं साक्ष्याद्यदति च रथं मुक्तिसदनं न जीवानां यं वै विषयति मनो वागवसरो नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं तथा ब्रह्मा नित्यं मुनिजनयुता यस्य पुरतश्चलन्ते नृत्यन्तो युतमुतरसेनानुगुणितं निबध्नन्ति नागा रथमपि च नागा युतबला नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं प्रभाते ब्रह्माणं शिवतनुभृतं मध्यदिवसे तथा सायं विष्णुं जगति हितकारी सुखकरं सदा तेजोराशिं त्रिविमथ पापौघशमनं नमामि श्रीसूर्यं तिमिरहरणं शान्तशरणं मतं शास्त्राणां तदनुरघुनाथेन रचितं शुभं चोङ्ग्राग्रामे तिमिरहरसूर्याष्टकमिदं त्रिसन्ध्यायां नित्यं पठति मनुजो नन्यगतिमांश् चतुर्वर्गप्राप्तौ प्रभवति सदा तस्य विजयम्